सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। भक्तिरेव गरीयसी न तु क्रमः। कश्चन पण्डितः ग्रामीणस्य कस्यचित् गृहस्य पार्श्वे स्थितेन मार्गेण गच्छन् आसीत्। तदवसरे सः ग्रामीणः कृषिकः भगवन्तं प्रार्थयत, हे भगवन्, आयाहि मम गृहं, भोजनं ते दास्यामि, श्रान्तः स्याः खलु त्वम्, आगच्छ अत्र, शय्यां ते परिकल्पयिष्यामि, तव पादौ संवाहयिष्यामि, व्यजनेन वीजयिष्यामि इत्येवम्। पण्डितेन एषा प्रार्थना श्रुता। देवः तु निराकारः, न तस्य देहादिकम्। एवं स्थिते सः कथं भुञ्जीत, कथं तस्य श्रान्तिः भवेत्, कथं वा सः शयेत? अस्य मूर्खस्य कृषिकस्य प्रार्थना तु सर्वथा असम्बद्धा। अविवेकी अयं मया सम्यक् बोधनीयः इति विचिन्त्य सः पण्डितः कृषिकस्य गृहं प्रविश्य, अये अविवेकिन्, भवता निराकारः भगवान् साकारत्वेन निर्दिश्यते, तस्य निद्राश्रान्त्यादिकम् अस्ति इति परिभाष्यते। एतत् महते पापाय। भगवान् न खादति न स्वपिति वा, सर्वथा अनुचितम् एतत् इति। एतस्य श्रवणात् कृषिकः नितरां दिग्भ्रान्तः। सः पण्डितं नमस्कृत्य अवदत्, आर्य, नाहं विद्यावान्, प्रार्थनाक्रममपि अहं न जाने, मदीयः प्रार्थनाक्रमः अनुचितः इति मया न ज्ञातमासीत्। सौभाग्येन भवान् अत्र उपस्थितः, कृपया योग्यः प्रार्थनाक्रमः बोध्यताम् इति। ततः पण्डितः तम् उपवेश्य शास्त्रीयं प्रार्थनाक्रमम् अबोधयत्। तदर्थं केचन मन्त्राः अपि तेन बोधिताः। सायङ्कालपर्यन्तम् अयं प्रयासः प्रवृत्तः। मया योग्यस्य प्रार्थनाक्रमस्य उपदेशेन कश्चन अज्ञानी उद्धृतः इति चिन्तयन् पण्डितः स्वगृहम् अगच्छत्। अनन्तरदिने प्रातः प्रार्थनार्थम् उपविष्टः ग्रामीणकृषिकः पण्डितेन उपदिष्टं प्रार्थनाक्रमं महता परिश्रमेण अपि स्मर्तुं न शक्तवान् एव। स्वस्य क्रमः अनुचितः इति सः जानाति, किन्तु पण्डितेन बोधितः क्रमः न स्मर्यते। अतः किं कर्तव्यता विमूढः सः नितरां परितप्तः अभवत्। आदिनं तस्य परितापः अनुवृत्तः। रात्रौ पण्डितस्य स्वप्ने प्रत्यक्षीभूय भगवान् अवदत्, भोः पण्डित, ग्रामीणस्य कृषिकस्य प्रार्थनाक्रमम् अनुचितं वदता त्वया महान् अपराधः कृतः। न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनाम् इति गीतावचनं किं त्वया न स्मर्यते? सः कृषिकः इदानीं स्वीयेन क्रमेण क्रियमाणं प्रार्थनाम् अनुचितां मन्यते। त्वया बोधितः क्रमः तेन न स्मर्यते, नितरां परिताम्यते सः, तस्मात् अहमपि परितपामि इति। भगवतः एतस्य वचनस्य श्रवणात् पण्डितेन विवेकः प्राप्तः। सः उषसि एव उत्थाय ग्रामीणकृषिकस्य गृहं गत्वा, भोः भ्रातः, त्वं स्वीयेन एव क्रमेण भगवन्तं प्रार्थयस्व। मया बोधितं विस्मृतम् इति चिन्तां मा कुरु। प्रार्थनायां भावः प्राधान्यम् आवहति, न भाषादिकं। भक्तिः गरीयसी। केनचिदपि क्रमेण दर्शिता भक्तिः भगवन्तं प्राप्नुयात् एव। अतः त्वं स्वीयेन पूर्वतनक्रमेण एव प्रार्थनां कुरु इति अवदत्। ग्रामीणे प्रार्थनायाम् उद्यते सति पण्डितः अपि तदीयं क्रममेव अनुसरन् प्रार्थनाम् अकरोत्।